हनुमानङ्गदो नीलो मैन्दो द्विविध एव च गजो गवक्षो गवयः शरभो गन्धमादनः पनसः कुमुदश्चैव हरो रम्भश्च यूथपः जाम्बवांश्च सुषेणश्च वृषभश्च महामतिः दुर्मुखश्च महातेजास्तथा शतबलिः कपिः एते चान्ये च बहवो वानराः शीघ्रगामिनः ते वायुवेगप्रणवास्तं गिरिं गिरिचारिणः अध्यारोहन्त शतशः सुवेलं यत्र राघवः ते त्वदीर्घेण कालेन गिरिमारुह्य सर्वतः ददृशुः शिखरे तस्य विषक्तामिव खेपुरीं तां शुभां प्रवरद्वारां प्राकारवरशोभितां ततः स रामो हरिवाहिनीपति विभीषणेन प्रतिनन्द्य सत्कृतः स लक्ष्मणो यूथपयूथसंयुतः सुवेलपृष्ठेऽन्यवसद्यदा सुखम्।